शुक्लाम्बरधरं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यद्यद्वरदवक्त्रभ्यवरिषद्यवरश्रतं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये वेदं वज्रनप्तारं शक्ते पौत्रमकल्मष पराशरात्मजं वन्दे शुकतातं तपोनिधिं वेदाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच धर्माणशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत किमेकं दैवतं लोके किं वाप्येकं परायणम् कमर्चन्तं प्राप्नुयुर्वा न वा शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः मुच्यते जन्तुर्जन्म संसारबन्धन श्रीभीष्म उवाच देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णामसहस्रेण पुरुषः सदतोत्थितः चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन्तु वन्नमस्यं च यजमानस्तमेव च निधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं सवैरच्चेन्नरः सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णु प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरुतिबीजम् देवकी नन्दन सृष्टेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रताङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामसामगस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शन काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् महाविष्णु प्रीत्यर्थे सहस्रनाम विनियोगः ध्यानम् विनोदन्वत्प्रदेशेषु चिमणिविलसत्सैकते मौक्तिकानाम् मालाकृप्त
मुक्तासनस्थस्फटिकमणिनिभैर्मुक्तिकैर्मण्डिताङ्गः शुभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीन पुनीयाधरनलिनगदा शङ्खपाणिर्मुकुन्दः भुक्पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्योच्च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमभिः अन्तस्तं यस्य विश्वं सुरनरकगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमः भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौस्तेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभि कौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्राननं जगद्बाहं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय ॐ विश्वस्मै नमः हरिः ॐ विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः परमात्मा च मुक्तानां परमागतिः अव्यय पुरुष साक्षी क्षेत्रज्ञोऽक्षर एव च योगविधान्नेदाविधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्व शिवस्तानुर्भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभुः प्रभुरीश्वरः स्वयम्भो शम्भुरादित्य पुष्कराक्षो महास्वरः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्वष्टा सविष्टस्तविरो ध्रुवः अग्रहश्चाश्वत कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतश्रीरकुद्धामा पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञ कृतिरात्मवान् सुरेशरणं धर्म विश्वरेता प्रजाभवः संवत्सरो व्याल प्रत्यय सर्वदर्शनः सर्वेश्वर सिद्ध सिद्धि सर्वाधिरष्टुरः प्रजा कपिरमेयात्मा सर्वयोग विनिस्पृतः सर्वसमनः सत्य समात्मा संवितः समः अमोघ पुण्डरीकाक्षो रुजकर्मा रुजाकृति रुद्रो भवजिर भद्रो विश्वयोनिश्वरेश्वराः अमृत शाश्वत स्थाणुर्वरारो महातपः सर्वविद्वानो विश्वसेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदविद्गवी चतुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्योः चतुर्दं चतुर्भुजः राजेष्णुर्भोजनं भोक्ता सहिष्णु जगदादिजः अनगो विजयो जेता विश्वयोनि पुनर्वसो उपेन्द्रो वामनप्रांशुरमोघश्रुतिरोचितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्तमो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाजते अनिर्देश वपुर्श्रीमानमेयात्मा महादृक् महेश्वासो महेवर्ता श्रीनिवासः
सतां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पति मनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापति अमृत सर्वदुःसिंह हन्नादा सन्निमान् शिरः अजो दुर्मर्षण शास्त्र विश्रुतात्मा दुरारिः गुरुतमोदाम सत्य सत्य पराक्रमः निमिषो निमिष सग्वी वाचस्पतिरुदारति कामने श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाः आवर्तनो निवर्तात्मा संवृत संप्रमर्दनः अह संवर्तको वह्निरनिरोधरणीधरः प्रसन्नात्मा विश्वभुग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः अलङ्केयोपमेयात्मा विशिष्टशिष्टगुच्यते सिद्धार्थ सिद्धि संकल्प सिद्धि साधनः विरागे विषभो विष्णुर्विषभर्वा विशोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः प्रजादद्धरो वाग्मी महेन्द्रो वसुतो वसो नैकरूपो बृहद्रूपजिविष्ट प्रकाशनः ओजस्तेजोद्युदितर प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रचन्द्रांशो भास्करद्युतिः अमृतां शूद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगतस्येतो दत्यधर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः जगद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित यश्च विचश्च यश्चेष्टचिकण्डी नहुषोरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः प्राणदो वासवानुजः अपानिधिरधिष्ठानामप्रमत्तः प्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो राजिदेव पुरन्दरः अशोकस्तारणस्तार शूरशौर्यजनेश्वरः अनुकूलशतावर्ता पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाख्य पद्मगर्भशरीरवत् महाद्धिरुद्धो रुद्धात्मा महाक्षो गरुडध्वजः अदलच्चरभो वेम समयज्ञो अभिर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः चरो रोहितो मार्गो हेदुर्धामोदरस्तः महीधरो महाभागो वेगवानमिताजनः भक्तो मनो देवस्तेघः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संसारस्थानदो ध्रुवः परर्थी परमस्पष्टा दुष्टः पुष्टः सुवेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुष प्राण प्राणद प्रणव प्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरलोकजः सुदर्शन काल परमेष्ठी परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तार प्रमाणं वेदमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णत्तविष्टावो धर्मयोगो महामगः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञो महेज्ञ कदस्तत्रं सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः मनोहरो जितक्रोधो वीरबाहुर्विदारणः वत्सरो वत्सलो वत्सी रत्नगर्भोदनेश्वरः अविज्ञाता सहस्रांशोर्विधाता कृतलक्षणः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः ज्ञानघ
गम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमभवदवत्कामः परिषत्तमः विनयो जय सत्यसन्धो दाता स्वतताम्पति देवो विनयितशक्ति मुकुन्दोऽमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोत्तकः अयो महार्हत्याभाव्यो जुजामित्रप्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः विलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीगजाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्दच्युषेणकनहाङ्कदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदास्ताङ्गोदितः कृष्णोदितः वरुणो वरुणो वृक्षा पुष्कराक्षो महामनाः भगवानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्या सहिष्णो गरिसत्तमः तन्वागण्डवरसुर्धारुणो रविणपदः दिवस्कृत् सर्वदृग्वासो वाचस्पतिरयो निजः जाम निर्वाणं भेषजं विषग सन्न्यासकृत्यमश्चान्तो निष्ठा शान्तिः परायणः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमतांवरः श्रीदश्री निवास श्रीनिधि विभावनः श्रीधर श्रीकर श्रेयान् श्रीमान् लोकत्रयाश्रयः सदानन्दो नन्दर्ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्कीर्ति चिन्ह संशयः उदेर्न सर्वदक्षशोरनिशशाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अच्युष्मानच्युतः कुम्भो विशुद्धात्मा विशोदनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिजजावीरचौरिचौरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिया हरिः कामदेव कामबालः कामी कान्तकृतागमः अनिर्देश वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्य ब्रह्मगद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकमो महाकर्मा महातेजो महारगः महाकर्तुर्महायज्वा महायज्ञो महाहविः सदप्रियस्तोत्रं सदिस्तोदारणप्रियः पूर्णपूरयिता पुण्य पुण्यकीर्तिरनामयः मनोजवत्ते तकरो वसुरेता वसुपदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सत्कति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासस्तु यामुनः वासो वासुदेव सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरो तापराजितः तीर्थमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्ति शताननः लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः वर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विजमशून्यो वृताधीरजलज्जलः मानदो मान्यो लोकस्वामी त्रिलोकदुर्ग सुमेधा मेधदो धन्या सत्यमेधाधराधरः सर्वशत्रुवृताम्बरः प्रग्रहो निग्रहो विग्रहो नैकशृङ्गो गदाग्रजः चतुर्मूर्ते चतुर्बाहो चतुर्व्यूह चतुर्गदिः चतुरात्मा चतुर्भाव चतुर्वेद विवेकपाः वर्तो निवृत्तात्मा दुर्जयो दुर्जगमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुदन्तो सन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः पद्मवत्सन्दरस्सन्दो रत्नलाभस्सुलोचनः अर्को वाजसन शृङ्गी जयन्तः सर्वविजयी वर्णमेन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः
కుముద కుందర కుంద పర్జన్య పావనో నరః అమృతాంశోమృతవపో సర్వజ్ఞ సర్వతోముఖః చతుర్దిక్చతుర్తాపనః నిగ్రోధోదంబరోత్పశ్చాడోరాంధ్రనిషూదనः అమూర్తిరనఘోచింత్యో భయగృద్భయనాశనः అధృతస్వధృతస్వాంస్య ప్రాంగ్వాంశో వంశవర్ధనः ఆశ్రమశ్రమణశ్యామ సుపర్ణో వాయువాహనः అపరాజిత సర్వసహో నియంత నియమో యమః అభిప్రాయ ప్రియార్వోర్వా ప్రియకృత్ ప్రీతివర్ధనः రవిర్విరోచన సూర్య సవితా రవిలోచనः అనిర్విణ్య సదామర్షి లోకాధిష్టానమద్భుతः స్వస్తి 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 భుక్ స్వస్తి దక్షిణः కుండలి చక్రీ విక్రమ్యోజిత శాసనః శబ్దాదిగత్ శబ్దగః శిశిరః శర్వరీకరः రక్తేజలో దక్షో దక్షిణ క్షమిణాంబరః విద్వత్తమో వీతభయ పుణ్య శ్రవణ కీర్తనः ఉద్ధారణో దుష్కృతిః పుణ్యో దుస్వప్ననాశనః వీరः రక్షణ సంతో జీవన పర్యవస్థితः అనందరో వానందస్యేర్యుజమన్యుర్భయాపగః చతురక్షో గభీరాత్మా విదిశో వ్యాధిశో దిశः అనాదిర్భూర్భువో లక్ష్మీ సువీరో రుచిరాంగదః జననో జన జన్మాదిర్భీమో భీమ పరాక్రమः ఆధార నిలయో దాదా పుష్పః స ప్రజాగరః ఊర్ధ్వగ సత్పదాచార ప్రాణద ప్రణవప్పణः ప్రాణం ప్రాణ నిలయ ప్రాణభిర్ప్రాణజీవనః తత్వం తత్వవిదేకాత్మా జన్మ మృత్యుజరాతిగः పూర్వవస్సవిస్తార సవిదాపవిదామగః యజ్ఞో యజ్ఞపతి యజ్వా యజ్ఞాంగో యజ్ఞవాహనः యజ్ఞభట్యజ్ఞభట్యజ్ఞే యజ్ఞభట్యజ్ఞ సాధనః యజ్ఞాంతగృద్యజ్ఞగుహ్యం అన్నమన్నాదయేవ చ ఆత్మయోనిత్వయం జాతో వైకానస్తామగాయనః దేవకీ నందన సృష్టాగిరీశ పాపనాశనः అంగవర్ణందగే యజ్ఞేశాంగదన్వాగదాధరః రతాంగపాణిరక్షోభ్య సర్వప్రహరణాయుధः ఓం జయ సర్వప్రహరణాయుధ ఓం నమ ఇతే వనమాలి గరీశాంగీ శంకీ చక్రీ జనందకీ హేమాన్ నారాయణో విష్ణుర్వాసుదేవో విరక్షతో వనమాలి గరీశాంగీ శంకీ చక్రీ జనందకీ శ్రీమన్నారాయణో విష్ణుర్వాసుదేవో విరక్షతో వనమాలి గరీశాంగీ శంకీ చక్రీ జనందకీ శ్రీమన్నారాయణో విష్ణుర్వాసుదేవో విరక్షతో శ్రీ వాసుదేవో విరక్షతో శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరాననే శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరాననే శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరాననే శ్రీరామ నామ వరానన ఓం నమ నమ ఇతి ఆర్తా విషణ్యాశిథిలాశ్చ భీతాః ఘోరేషు చ వ్యాధిషు వర్తమానాః సంకీర్త్య నారాయణ శబ్దమాత్రం విముక్త దుఃఖా సుఖినో భవంతు ఆర్తా విషణ్యాశిథిలాశ్చ భీతాః ఘోరేషు చ వ్యాధిషు వర్తమానాః సంకీర్త్య నారాయణ శబ్దమాత్రం విముక్త దుఃఖా సుఖినో భవంతు ఆర్తా విజన్నా శిథిలాశ్చ వేదాః ఘోరేషు వ్యాధిషు వర్తమానాః సంకీర్తనారాయణ శబ్దమాత్రం విముక్త దుఃఖాత్తికినో భవంతు సదా సర్వత్ర గోవింద నామ సంకీర్తనం గోవింద గోవింద